उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज त्रैविक्रमादिचरितं विबुधास्तु वन्दे भाषापतिः पठति वासरशुद्धिमा లక్ష్మీ రమణ గోవింద వెంకటరమణ గోవింద లక్ష్మీ రమణ గోవింద బాలా साहेब की जय जय हो बाला साहेब तेरी जय हो वेंकटाचलपते तव सुप्रभातम् तमङ्गलास्ते धामाश्रयन्ति तभातम् इत्थं वृषाचलपतेरिह सुप्रभातम् भातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्तियतारुणितातुलनीलतनो कमलायतलोचनलोकपते मुखपञ्चमुखप्रमुखाखिल दैवतमौलिमणे शरणागतवरुवेलकृतैरपराधशतैः नायक राम रमेश विभो वरदो भवदेवदयम् रजनीचर राजतमो मिहिरं महनीयमभयागत्य सेवां करोमि जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसि सर्वशेषिम् स्वामिं सुशीलसुलभाश्रुतपारिजात श्रीवेङ्कटेश स्वामिं सुशीलसुलभ